उमापति महादेव की जय। द्वादश ज्योतिर्लिंग स्तुति। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओमकारं मल्लेश्वरम् परल्यां वैद्यनाथं च डाकिन्या भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्या तु विश्वेशं त्र्यम्बकं गोमतीतटे हिमालये तु केदारं धूष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नर सप्तजन्म कृतं पापं स्मरणेन विनश्यति। इति द्वादश ज्योतिर्लिंगस्तुति संपूर्णम्। उमापति महादेव की जय।